स्वयं निखातः गर्तः। दृढव्रती राजा त्रिविक्रमः पुनः अपि वृक्षस्य समीपं गत्वा तत्र लम्बमानं शवम् आदाय स्कन्धे स्थापयित्वा यथा पूर्वं मौनेन श्मशानाभिमुखं प्रस्थितः। तदा शवान्तर्गतः वेतालः, भोः राजन्, एतादृशे भयङ्करे श्मशाने एतस्मिन् मध्यरात्रसमये अपि किमर्थं व्यर्थं प्रयत्नं करोति भवान्? किं वा साधयितुं प्रवृत्तः भवान्? यदि भवान् अद्भुतशक्तिसम्पादने आसक्तः अस्ति तर्हि तदर्थम् अनेके मार्गाः सन्ति एव किल। यतः तपःसाधनेन अपि अद्भुतशक्तयः वशीभवन्ति। तादृशीं शक्तिं प्राप्तवद्भिः सिद्धपुरुषैः अद्भुतशक्तयः परोपकाराय एव उपयोक्तव्याः भवन्ति। अन्यथा ताः एव शक्तयः तेषां विनाशाय एव भवेयुः कदाचित्। एवं स्थिते अपि कश्चन सिद्धमन्त्रः महामुनिः स्वार्थाय एव स्वस्य तपःसिद्धिम् उपयुक्तवान्। तथापि तस्य शक्तिः फलप्रदा अभवत्। तस्य कापि हानिः न अभवत्। एषः अंशः भवतः अपि अग्रे मार्गदर्शकः भवतु इति उद्देशेन तद्विषयिकां कथां कथयामि, शृणोतु तावत् इति वदन् कथाम् आरब्धवान्। पूर्वं पद्माकरः रत्नाकरः चेति सहोदरौ आस्ताम्। अग्रजः पद्माकरः वाणिज्ये कुशलः आसीत्। रत्नाकरम् अपि आत्मना सह वाणिज्यार्थं प्रेरितवान् सः। किन्तु रत्नाकरः तत् निराकृत्य अहं विदेशं गत्वा उन्नताध्ययनं कर्तुम् उत्सुकः अस्मि। पित्रार्जितसम्पत्तेः मदीयं भागं मह्यम् अर्पयतु भवान् इति अग्रजं सूचितवान्। तदा पद्माकरः अनुजे रत्नाकरे विश्वस्य ग्रामज्येष्ठानां पुरतः एव पितृसम्पत्तिं विभज्य अर्धभागं तस्मै दत्तवान्। तं भागं स्वीकृत्य रत्नाकरः विदेशेषु अटन् सर्वं धनं विलासी जीवनाय व्ययीकृतवान्। अन्ते रिक्तहस्तः सन् सः ग्रामम् आगतवान्। भ्रातुः समीपम् आगत्य सर्वं धनं चोरैः अपहृतम् इति असत्यवचनम् उक्तवान् सः। भवान् मम गृहे एव वासं करोतु इति सूचितवान् पद्माकरः। तदा रत्नाकरः उक्तवान्, स्वाभिमानवान् पुरुषः अन्यस्य आश्रये न वसति। स्वावलम्बी भवितुम् इच्छति सः। अतः भवान् किञ्चित् धनं ऋणरूपेण ददातु, तेन अहं वाणिज्यं करिष्यामि इति। तस्य वचनं श्रुत्वा विहस्य अवदत् पद्माकरः, स्वाभिमानिनः वाणिज्यार्थं मूलधनम् अपि स्वयं सम्पादयन्ति, न तु अन्येभ्यः स्वीकुर्वन्ति। अतः भवान् योग्याम् एकां कन्यां परिणयतु। अस्मिन् एव ग्रामे लक्ष्मीपतेः पुत्री कनका भवतः अनुरूपा अस्ति। तां परिणीय तस्याः धनेन एव वाणिज्यस्य आरम्भं करोतु इति। ततः मासाभ्यन्तरे एव रत्नाकर-कनकयोः विवाहः प्रवृत्तः। वाणिज्ये अकुशलः रत्नाकरः यद्यपि महान्तं लाभं न प्राप्तवान्, तथापि जीवननिर्वहणार्थं यावत् आवश्यकं तावत्तु धनं प्राप्नोति स्म। कालक्रमेण पुत्रत्रयं जातं तस्य। पद्माकरस्य तु एकः एव पुत्रः आसीत्। यदा सः 10 वर्षीयः आसीत् तदा एव तस्य माता दिवङ्गता। पद्माकरः पत्न्यां विशेषानुरागवान् आसीत्। पत्न्याः चिरविरहं सोढुम् अशक्तः सः विरक्तः जातः। सः वैराग्येण सुतस्य समग्रसम्पत्तेः च रक्षणादायित्वम् अनुजाय रत्नकराय समर्प्य तपः कर्तुं हिमालयं गतवान्। तेन च रत्नाकरः महाधनिकः अभवत्।
तयोः दम्पत्योः मनसि भयम् आसीत् यत् पद्माकरस्य पुत्रः सुन्दरः यदा युवकः भविष्यति तदा तस्मै सर्वा सम्पत्तिः दातव्या भविष्यति इति। अतः रत्नाकरः एकम् उपायं चिन्तितवान्। तदनुसारं सः अग्रजस्य पुत्रस्य मनः एव स्वस्य नियन्त्रणे स्थापितवान्। आरम्भे सः एवम् उपदेशं कृतवान्। पुत्र, अहम् अधिकं शास्त्रादिकम् अधीतवान्, अतः एव नानाविधैः दुरभ्यासैः ग्रस्तः सन् अहं सर्वां सम्पत्तिं नष्टां कृतवान्। ततः भवतः पित्रा मम अध्ययनं स्थगितम्, तेन मया महान् लाभः प्राप्तः, अतः भवान् अपि अध्ययनं त्यजतु इति। तच्छ्रुत्वा सुन्दरः अध्ययनं समग्रतया त्यक्तवान्। अनन्तरम् अपि एकस्मिन् दिने रत्नाकरः सुन्दरम् आहूय, सुन्दर, अस्मिन् ग्रामे बहवः जनाः भवतः पितुः विश्वासपात्रताम् आपन्नाः आसन्, तथापि भवतः समग्रं पोषणदायित्वं मह्यं दत्तम् अस्ति भवतः पित्रा। एतेन सिद्धं यत् भवतः पितुः अहम् एव अत्यन्तं विश्वासपात्रम् इति। मत्तः एव भवतः प्रगतिः सेत्स्यति इति खलु भवतः पितुः आशयः इति उक्तवान्। एतत् सर्वं सत्यमेव इति चिन्तयन् सुन्दरः पितृव्यस्य वचनम् एव पालितवान्। ग्रामस्थाः केचन यदा तस्य पितृव्यं निन्दितवन्तः तदा सुन्दरः तेषु क्रोधं प्रदर्श्य तेषां मुखपिधानं कृतवान्। पुनः कदाचित् रत्नाकरः सुन्दरम् उद्दिश्य, एतत् ऐश्वर्यं शाश्वतं न स्थास्यति, अतः शरीरश्रमेण अस्माभिः कार्यं कृत्वा धनं सम्पादनीयम्। भवान् अपि इतः परं गृहे सर्वकार्याणि करोतु इति उक्तवान्। ततः सुन्दरः गृहकर्मकरेषु अन्यतमः अभवत्। पुनः अन्यास्मिन् दिने रत्नाकरः सुन्दरम् आहूय, अन्ये अत्र किमपि कार्यं न कुर्वन्ति इति भवान् चिन्तयेत् कदाचित्। एतत् न उचितम्। वस्तुतः चिन्तनम् एव अस्माकं प्रबलशत्रुः। भवतः पिता अपि पत्न्याः मरणेन चिन्तां प्राप्तवान्। अन्ते वैराग्यतः सर्वं त्यक्त्वा हिमालयं गतः। अतः भवतः पोषणं, भवतः चिन्तनादायित्वं चापि वयम् एव निर्वक्ष्यामः। भवान् तूष्णीं भवतु इति उक्त्वा तस्य उपरि पूर्णं नियन्त्रणं प्राप्तवान्। ततः प्रभृति सुन्दरः आलोचयितुं प्रयत्नम् अपि न कृतवान्, किन्तु तदा तदा पितृव्यस्य विषये सः कोपं प्राप्नोति स्म। एतत् ज्ञात्वा रत्नाकरः, पुत्र, एवं ज्येष्ठेषु कोपः न करणीयः। कोपः कृतः चेत् मातापित्रोः दुःखं भवति। यदि भवान् ज्येष्ठानां दूषणं करोति तर्हि स्वर्गस्था भवतः माता दुःखम् अनुभवति। हिमालये स्थितः पिता रोगेण पीडितः भवति इति वदन् सुन्दरस्य मनसि भयम् उत्पादितवान्। ततः परं तु सुन्दरः शान्तिमूर्तिः एव अभवत्। सुन्दरस्य एतादृशीं परिस्थितिं दृष्ट्वा खिन्नाः ग्रामस्थाः केचन रत्नाकरं सन्मार्गेण गच्छतु इति उपदिष्टवन्तः। तदा रत्नाकरः उक्तवान्, एतस्य पिता सन्यासी, एषः अपि तथा एव सन्यासीजीवनं यापयितुम् इच्छति। एतत् तस्य सौभाग्यम्। यथा भगवान् शङ्करः तथा एषः अपि महत् मनस्थैर्यं सम्पादितवान् अस्ति। सर्वैः एवं वैराग्यं न प्राप्यते। यद्यपि वयम् अपि तथा वैराग्यं प्राप्तुम् इच्छामः, तथापि तादृशं सौभाग्यम् अस्माकं कुतः भवेत्? अतः एषः नूनं भाग्यवान् इति। पितृव्यस्य एतानि वचनानि श्रुत्वा सुन्दरः अत्यन्तं हर्षं प्राप्नोति स्म।
सः आत्मानं भाग्यवन्तं मन्यमानः तद्भाग्यं पितृव्यस्य अनुग्रहात् एव इति निश्चितवान्। एवं वर्षचतुष्टयं यापितं तेन। अत्रान्तरे हिमालयतः तपः समाप्य आगतवान् पद्माकरः। तपः प्रभावेन काश्चन अद्भुतशक्तयः तस्य वशं गताः आसन्। तेन मनसः शान्तिः अपि सम्पादिता आसीत्। पुत्रं द्रष्टुम् इच्छन् सः ग्रामम् आगतवान्, किन्तु तस्य मुखं श्मश्रुयुक्तम् आसीत्, अतः कोऽपि तं न अभिज्ञातवान्। मुनिः इव पद्माकरः स्वस्य गृहस्य पुरतः आगत्य स्थितवान्। रत्नाकरः अपि तं कञ्चन मुनिं भावयन् गृहस्य अन्तः आगच्छतु इति विनयेन प्रार्थितवान्। गृहे तस्य सेवार्थं सुन्दरः एव नियुक्तः अभवत्। सुन्दरः श्रद्धया सेवां करोति स्म। अल्पे एव काले पद्माकरः सुन्दरस्य परिस्थितिं ज्ञातवान्। अयि बाल, भवान् अस्ति अस्य गृहस्य स्वामी, किमर्थम् एवं सेवकः इव कार्यं करोति भवान् इति तं पृष्टवान् पद्माकरः। तदा झटिति उत्थाय सुन्दरः, एतत् मम सौभाग्यम् इति उक्तवान्। तदा पद्माकरः खेदेन, बालक, भवतः पितृव्यः अत्यन्तं दुष्टः अस्ति, सः इदानीं भवन्तं वञ्चितवान् अस्ति इति उक्तवान्। तत्क्षणे एव सुन्दरः कोपदृष्ट्या पितरं पश्यन् अन्तः गत्वा रत्नाकरं प्रति, भवान् दुष्टः इति, वञ्चकः इति च सः सन्न्यासी वदन् अस्ति। एतत् सर्वं सोढुम् अहम् असमर्थः, अतः तस्य सेवां कर्तुं न इच्छामि अहम् इति उक्तवान्। रत्नाकरः सुन्दरेण सह सन्न्यासिनः समीपम् आगत्य, भवान् नूनं श्रेष्ठसन्न्यासी स्यात् इति चिन्तितवान् आसम्, किन्तु भवान् अपि अन्ये इव मां दुष्टः, वञ्चकः इति निन्दन् दूषयन् च अस्ति किल। एषः मम भ्रातुः सुतः मत्प्राणसदृशः अस्ति। मम विषये कम् अपि अपचारं न सहते एषः। एतत् सर्वं सम्यक् जानातु भवान् इति उक्तवान्। तदा पद्माकरः, आम्, अहं नूनं ऋषिपुङ्गवः एव, अतः भवतः सर्वविधान् वञ्चनाप्रकारान् जानामि, किन्तु मम विषये भवतः सन्देहः अस्ति किल। तत् परिहाराय सुन्दराय एकं वरं दातुम् इच्छामि इति कोपपूरितस्वरेण उक्तवान्। अनन्तरं सुन्दरं दृष्ट्वा, अन्येषाम् अपायः यथा न स्यात् तथा कञ्चन वरं प्रार्थयतु इति उक्तवान्। सुन्दरः रत्नाकरं दृष्टवान्। रत्नाकरः सङ्केतेन वरं प्रार्थयतु इति सूचितवान्। अहं भाग्यवान्, यतः मम सर्वं दायित्वं स्वीकृतवान् अस्ति एषः मम पितृव्यः, अतः मह्यम् आवश्यकं किमपि नास्ति इति उक्तवान् सुन्दरः। तदा हृष्टः रत्नाकरः गर्वेण, दृष्टवान् किल भवान्, स्वयं चिन्तयितुम् अपि मम भ्रातुष्पुत्रस्य सामर्थ्यं नास्ति इति उक्तवान्। पद्माकरः सर्वं ज्ञातवान्। मम पुत्रः सर्वथा अप्रयोजकः जातः अस्ति, कथं एषः उद्धरणीयः इति सः क्षणकालं यावत् चिन्तितवान्। तावती काले रत्नाकरः एव सुन्दरं प्रति, सुन्दर, एषः ऋषिवरः महिमावान् इति भाति। सः स्वयम् इदानीं वरं दातुम् इच्छति, अतः भवान् तिरस्कारं मा करोतु इति उक्तवान्। तदा सुन्दरः विचारम् अकृत्वा उक्तवान्, इतः परं मम सर्वं सौभाग्यं पितृव्यस्य अधीनं भवतु, तस्य भाग्यं मदीयं भवतु। एतस्मात् ऋते पितृव्यस्य सन्तोषकरम् अन्यं कमपि वरं न जानामि इति। पद्माकरः तथास्तु इति उक्तवान्। तस्मिन् एव क्षणे सः वरः फलितः।
तदारभ्य सुन्दरः गृहस्य स्वामी अभवत्। रत्नाकरः तस्य अधीनः अभवत्। तस्य चिन्तनसामर्थ्यम् अपि नष्टम् आसीत्। सामान्यः सेवकः अभवत् सः। पद्माकरः सन्तोषेण पुनः हिमालयं गतः। एवं कथां समाप्य वेतालः, राजन्, तान्त्रिकाः मान्त्रिकाः वा स्वशक्तीनाम् उपयोगं स्वार्थाय एव कुर्वन्ति, किन्तु ऋषयः, तपस्विनः, सत्पुरुषाः वा तथा न कुर्वन्ति। यदि ते तथा कुर्वन्ति तर्हि तेषां सिद्धयः फलदायिन्यः न भवन्ति। किन्तु पद्माकरः स्वार्थबुद्ध्या एव वरं दत्तवान्। सः वरः भ्रातुः अनिष्टकारकः अपि आसीत्। तथापि सः वरः कथं फलितः? एतत् अधार्मिकं किल? एतत् सत्पुरुषाणां कर्म नास्ति किल? एतेषां समाधानं ज्ञात्वा अपि भवान् न वदति चेत् भवतः शिरः सहस्रधा भग्नं भवति इति उक्तवान्। तदा मौनं स्थातुम् अशक्तः त्रिविक्रमः उक्तवान्, दुराशः रत्नाकरः पद्माकरस्य पुत्रस्य चिन्तनसामर्थ्यम् अपि नाशयित्वा जडवस्तुस्तरे तं स्थापितवान् आसीत्। तस्य परिमाणतः एव सः आत्मना निखातं गर्ते स्वयं पतितः। प्रथमम् एव नयनवञ्चकस्य रत्नाकरस्य प्रशंसां श्रुत्वा सुन्दरस्य मनसि अहं भाग्यशाली इति भावना दृढा जाता आसीत्। तथैव पितृव्यः दौर्भाग्यवान् इत्यपि अभिप्रायः दृढः जातः आसीत्। अतः सः अन्येषाम् अनुपकारकं पितृव्यस्य उपकारकं वरं प्रार्थयितुम् इच्छन् परोपकारबुद्ध्या एव तं वरं प्रार्थितवान्। अतः एव सः वरः फलितः। अपि च यदि सः पद्माकरः इच्छेत् तर्हि स्वशक्तीः उपयुज्य रत्नाकराय शापं दातुम् अपि समर्थः अभविष्यत्। तथापि सः तथा न कृतवान्। उपायेन दुष्टदण्डनं कृत्वा स्वार्थं विना हिमालयं गतवान्। सर्वत्र दुष्टानां दण्डनं धर्मसम्मतं कार्यम् इति। एवं वदता राज्ञा मौनभङ्गः कृतः आसीत्। अतः वेतालः ततः अदृश्यः भूत्वा वृक्षस्य शाखाम् अवलम्बितवान्।